योगी योगिनम्बरः नमो भ्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। एतदतर्वशीर्षंयोधीते शुभ्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापापात्मुच्यते सायमधेयानो दिवसकृतं पापं नाशयति प्रातरधेयानो रात्रिकृतं पापं नाशयति सायं व्रतप्रयुञ्जाना पापो पापो भवति धर्मार्थकाममोक्षं च भिन्नति इदमतारुशीर्षमशिष्याय न ध्येयं यो यदि मोहाद्रासति सपभीयान् भवति सहस्रावर्तनाभ्यं यं काममधीते तन्तमनेन साधयेत् अनेन गणपतिमविषिञ्चति शवाग्नी भवति चतुर्थ्यामनस्नं जपति स विद्यावान् भवति इत्यतर्वणवाक्यां ब्रह्मोऽध्याचरणं विद्यानुविभेद कदाचरेति यो दूर्वाङ्गुरैर्जयति स विश्रवणोपमो भवति यो लाजैर्जयति स यशो वा